पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणी दुर्गसंसार સાગરસ્ય કુલોદ્ભવામ. જેનો અર્થ થાય છે મારી મનોવૃત્તિને અનુસરનારી, મનને આનંદ આપનારી તથા વિકટ સંસાર સમુદ્રમાંથી તરાવનારી અને સારા કુલમાં જન્મેલી હોય તેવી મને પત્ની આપો. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર સાગરસ્ય કુલોદ્ભવામ. પત્નીમ મનોરમાં દેહીમ મનોવૃત્તાનુસારિણીમ તારિણીમ દુર્ગ સંસાર
सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार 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 सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार
सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार
सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार
सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार
पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् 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 पत्नीं मनोरमां देहीं मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्